भूषणानि सततं वाग्भूषणं भूषणं वाग्भूषणं भूषणम् सौन्दर्यलहरी सिद्धशक्त्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं सौरिः कथमपि सहस्रेण शिरसा हरः संशुद्ध्यैनं भजति पसितो धूडनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य सबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराबीजविनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुर्पौष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायोधनरथः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात् ते लब्ध्वा जगदिदमनङ्गो विजयते वणत्काञ्चीदाम कलिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्ताम्नः पुरमधिदुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिव पर्यन्तनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपूरे उतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोबिभ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि विभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलया त्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्यात् अमरललना यान्ति मनसा
तपोभिर्दुष्प्रापामभिसायुज्य पदवीं नरं वर्षीयांसं नयन विरसं नर्म सुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्रुट्यत्काञ्चो विगणितदुकूलायुवतयः शितौ षट्पञ्चाशदधिकपञ्चाशदुदके उदासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषाम् अविवरितव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणा स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधत्ते मधुक्षीरद्राक्षा मधुरि मधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्या तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वचिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदन कमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वी अरुणिमणिमग्नां स्मरति यः भवन्तस्यत्रस्य वनहरिणशालीननयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणकणिका मुखं बिन्दुं कृत्वा कुशयुगमदस्तस्य ददतो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकलां ससज्जः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु रमयति रवीन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदित्वा माधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरपृष्टान् दृष्ट्या सुखयति सुधाधारशिरया कटिल्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णां विवरितमलानां तव कलां महापद्माटव्यां वृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानादलहरीं भवानि त्वं दासे मयि वितर दृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वमितयः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुजाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं कथितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थिता हेते शश्वन् मुकुलितसरोत्तंसमकुटाः विरिञ्चित् पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो
भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पम् सकलमपि मुद्रा विरचना गति प्रादक्षिण्या रमणमसनाद्याहुति विधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्याय तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विवर्जन्ते विश्वे विधिशतमखाद्यादिविशदः कराळं यच्छ्वेलं कवळितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटवविदः कठोरे कोटीरे स्खलसिजहिजम्भारिमकुटम् रणं रेष्वेतेषु प्रसभमुपयातस्य भुवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्दृढिभिरणिमाद्याभिरभितः निषेवे नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितः सत्तः सिद्धि प्रसव परतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रम् क्षितितलमवागीतरदिदम् शिवशक्तिः कामः क्षितिरधरविः स्मरोऽहं सस्यग्रः तदनु च परामारहरयः अमीरुल्लेखाभिः स्त्रिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरविकृतधारासुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरमक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी जयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुस्सारथिरसि त्वमापस्त्वं भूमि त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन विभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिज्युतिधरं परं शम्भुं वन्दे परिमिलितपाशं परचिता यमाराध्यं भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति शिवालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवी अपि शिवसमानव्यवसिताम् योगाञ्चायाञ्चाः शशिकिरणसारूप्य सरणे विरूपान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलः संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदालापादष्टादश गुणित विद्या परिणतिः यदा धत्ते दोषात् गुणमखिलमध्यापयैव तव स्वाधिष्ठाने उतमहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं ताञ्च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वं तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्ना भरणपरिणध्येन्द्रधनुषम् तव श्यामं मेघं
कमपि मणिपूरैकशरणम् निषेवे वर्षन्तम् हरमिहिरतर्कम् त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उहाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनक जननी मज्जगदिदम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते।